ओम नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं य पटेलरः न च विघ्नमयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपेत् गणपति स्तोत्रं षट्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादा त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्ता प्रियेति सुगति बलप्रदेति विद्यापदेति गरेति जयस्तु वन्ति तेभ्यो यमेव त्वं वैष्णवे शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं समस्तमेतत् त्वं वै प्रसन्ना भूमुक्तिहेतु गणेशाम्बिकाभ्यां नमः प्रार्थना पूर्वकं अनन्तकोटि नमस्कारान् समर्पयामि।